गोर्या प्रिय एव तस्य। वन्दे गुरो श्रीचरणारविन्दम्। किन्तु प्रभोर्य प्रिय एव तस्य वन्दे गुरो श्रीचरणारविन्दम्। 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 यस्य प्रसादाद् भगवत्प्रसाद, यस्य प्रसादन्न गति कुतोऽपि। यस्य प्रसादाद् भगवत्प्रसाद, यस्य प्रसादन्न गति कुतोऽपि। ध्यायं स्तुवंस्तस्य यशास्त्रिसन्ध्यं वन्दे गुरो श्रीचरण।